हरिः ॐ। ॐ विश्वं विष्णुवषट्कारो भूतभव्यद्भवत्प्रभु भूतकृतभूतभुद्भाव भूतात्मा भूतभावनः भूतात्मा परमात्माश्च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षरेव च जोगो जोगविदं नेता प्रधानपुरुषेश्वरः नारसिंह वपु श्रीमान् केशवः पुरुषोत्तमः सर्वः शिवस्थाणो भूतादिनिधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभुः शम्भुरादित्य पुष्कराख्यो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो हृषिकेश पद्मनाभमरप्रभो विश्वकर्मा मनुष्टस्त्वस्तविष्टस्तविरध्रुवः अग्राह्यः शाश्वत कृष्णो लोहिताख्य प्रतर्दनः प्रभृतस्त्रीककुब्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठश्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्ष कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेतः प्रजाभवः अह संवत्सरो व्याळः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धि सर्वादिरच्युतः वृषा कपिरमयात्मा सर्वयोगविनिश्रुतः वशुर्वशुर्मनः सत्य समाप्ना समेतः समः मामोघः पुण्डरीकाख्यो वृषकर्मा वृषाकृतेः रुद्रबाहु शिरा बभ्रो विश्वजोनिः शुचिस्रवः अमृतः शाश्वतस्थाणो वरारोहो महातपः सर्वगः सर्वविद्भानो विश्वक्सेनो जनार्दन वेद वेदांगो वेदविद कविः लोकाध्यक्ष सुराध्यक्ष धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्व्यूह चतुर्द्रष्ट चतुर्भुजः भ्राजिष्णु भजनं भोक्ता सहिष्णु जगदाधिजः अनघ विजयो जेता विश्वजोनिः पुनर्वसुः उपेन्द्र वामन प्रांशु रमघ शुचिरुज्जितः अतीन्द्रः संग्रह सर्गो धृतात्मा नियमयमः वेद्य वैद्य सदा जोगी वीरः माधव मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धि महावीर्यो महाशक्ति महाद्युते अनिर्देश्य वपु श्रीमान् मेयात्मा महाद्रिदृक् महेश्वासो महेर्भर्ता श्रीनिवासः सतां गदे अनिरुद्ध सुरानन्दो गोविन्दो गोविनं पदेः मरीचिदमनो हंस सुपन्नो भुजगोत्तमः हिरण्यनाभ सुतपः पद्मनाभ प्रजापतेः अमृत्यो सर्वदृक्सिंह सन्धात सन्धिमान् स्थिरः अजोर्दुर्मर्षण शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्य सत्य पराक्रमः निमिषो निमिषः सग्वीर वाचस्पतिरुदारदिः अग्रणी ग्रामणिः श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राख्य सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः सप्रमर्दनः अहसंवर्तको बह्निरनिलो धरणीधरः सुप्रसादः प्रसात्नात्मा विश्वदृग् विश्वभुग्विभुः सत्कर्ता सत्कृतः साधु जह्नु नारायणो नरः असांख्योय प्रमेयात्मा विशिष्ट शिष्ट कृच्छ्चिः सिद्धार्थ सिद्ध संकल्प सिद्धिदः सिद्धिसाधनः वृषा हि वृषभो विष्णु वृषपर्वा वृषोदरः वर्धन वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मे महेन्द्रो वसुदो वसुः नैकरूप बहुद्रूप शिविविष्टः प्रकाशनः ओजस्तेजोदितोद्धरः प्रकाशात्मा प्रतापनः रुद्धस्पष्टाक्षर मंत्र चंद्रा सुभास्करद्युतेः अमृतासुद्भवो भानु शिशविन्दु सुरेश्वरः औषधं जगतः सेतु सत्यधर्म पराक्रमः भूतभव्यभवत्नाथ पवनः पावनन्नळः कामः कामकृत्कान्तः काम कामप्रदः प्रभो जुगादिकृज्जुगावर्तो नैकमायो महासनः अदृश्य अव्यक्तरूपश्च सहस्रजित् अनन्तजित् इष्टो विशिष्ट शिष्टेष्ट शिखण्डिनः सब्रुषः क्रोधः क्रोधकृत्कर्ता विश्वबाहु महेर्धरः अच्युतः प्रदितः प्राणः प्राणदो वासवानुजः अपां निधिरधिष्ठान प्रमत्तः प्रतिष्ठितः स्कंद स्कंदधरो दौर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकसारणस्तारः सुरसौरिजनेश्वरः अनुकूलः सतावर्त पद्मे पद्मनिवेक्षणः पद्मनाभरविन्दाख्य पद्मगर्भ
गर्भ शरीरभूत महर्दिरुद्धो बुद्धात्मा महाख्यो गरुडध्वजः अतुलः सर्वभीम समयज्ञो हवे हरिः सर्वलक्षणलक्षणो लक्ष्मीवान् समितिञ्जयः भिक्षुरहितां मार्गो हेतु दामोदरसः महीधरो महाभागो वेगवान् वितासनः उद्भव क्षवणो देव श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थान संस्थान स्थानो दध्रुव परार्धि परमस्पष्ट स्तुष्ट पुष्ट सुवेक्षण राम विराम वीरजो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्म धर्म विदुत्तमः वैकुण्ठः पुरुषः प्राण प्राणदः प्रणवाप्लुतो हिरण्यगर्भ शत्रुघ्न व्याप्तो वायुरदख्यजः ऋतुः सुदर्शनः काल परमेष्टि परिग्रह उग्र संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तार स्थावर स्थानो प्रमाणं बीजमव्ययम् अर्थो अनर्थ महाकोशो महाभोगो महाधनः अनिर्विण्णः स्थविष्टो आभूधर्मयूपो महामखः नैक्षत्र नैव नैक्षत्री क्षम क्षामः समीहनः यज्ञयुज्यो महेज्यश्च क्रतु शत्रं सदां गतेः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं शुभ्रतः सुमुखः सूक्ष्मः सुखो सः सुखदः श्रुत मनोहरोजितक्रोधो वीरबाहुविदारणः स्वापनः स्ववसो स्वाव्यापी नैकात्मा नैककर्मकृत वत्सर वत्सर वस्ति रत्नगर्भधनेश्वरः धर्मकृद्धर्मे सदसतक्षरमक्षरम् अविज्ञात सहस्राशु विधाता कृतलक्षणः गवस्ति नैमिः सत्त्वस्थः सिंहभूतो महेश्वरः आदिदेव महादेवो देवेशो देवबुद्गृहो उत्तरो गोपतिगोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभूद्भोक्ता कपीन्द्र भूरि दक्षिणः सोमप्पो अमृतपः सोमः पुरुषोत्तमः विनोयोजय सत्यसंदो दर्शः सत्वतं पदे जीवो विनयिता साकी मुकुंदो मितविक्रमः अम्भोनिधिरनन्तात्मा महोदधिशयन्तकः अजो महाः स्वाभाव्यो गीतामित्रः प्रमोदनः आनन्दनन्दनो नन्द सत्यधर्मात्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपदेः त्रिपदस्त्रिदशाध्यक्ष महाशृङ्गः कृतान्तकृत महावराहो गोविन्दः सुषेणः कनकाङ्गदे गुह्यो गभीरो गहन गुप्तशक्रगदाधरः वेधास्वङ्गोजितः कृष्णद्रूढो संकर्षणोच्युतः वरुणो वारुण वृक्ष पुष्कराख्यो महामनः भगवान् भगानन्दे वनमालिहलायुधः आदित्यो ज्योतिरादित्यः सहिष्णु गतिसत्तमः सुधन्वाखण्ड परशुदारुणो द्रविणप्रदः दिवस्पृक् सर्वदृग्व्यासो वाचस्पतिरजोन्निजः त्रिसामः साम निर्वाणं भेषजं विशक् संन्यासकुचम सन्तो निष्ठशान्तिपरायणं शुभांग शान्तिदसुष्टा कुमुदः कुवलेशयः गोहति गोपतिर्गुप्ता वृषभाख्यो वृषप्रियः अनिर्वर्ति निवृत्तात्मा संक्षेप्ता क्षमकृच्छिवः श्रीवत्सवख्या श्रीवासः श्रीपतिः श्रीमताम्बरः श्रीधः श्रीसः श्रीनिवास श्रीनिधिः श्रीविभावनः श्रीधः श्रीकर श्रेय श्रीमङ्गलोकत्रयाश्रयः स्वख्यशृङ्गः सदानन्दो नन्दिर्ज्योतिगणेश्वरः विजितात्मा वीर्यात्मा सत्कीर्तिच्छिन्नसंशयः उदीर्णः सर्वतः सख्युरनिशः शाश्वतस्थिरः भूषयभूषणवृत्ति विशोकः शोकनाशनः अजिष्मानच्चिदस्कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः कालनेमिनिः वीरः शौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशवः केशिः हरे कामदेव कामकाल कामी कांतः कृतागमः अनिर्देश्य बभु विष्णु वीरो अनंत धनंजयः ब्रह्मण्य ब्रह्मकृत ब्रह्म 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 विवर्धनः ब्रह्मविद् ब्रह्मण ब्रह्मे ब्रह्मज्ञ ब्राह्मण प्रियः महाक्रम महाकर्मा महातेजो महोरगः महाकर्तु महायज्ञ महाज्ञो हवेः स्तभ्य स्तव प्रिय स्तोत्रं स्तुति स्तोतारण प्रियः पुण्यः पुरयिता पुण्य पुण्यकीर्तिरनामयः मनोजवस्थित करो वसुरेता वसुप्रदः वसुप्रदो वासुदेव वसुमना हविः सद्गतिः सत्कृतिः सत्ता सद्बुद्धिः सत्परायणः सुरसेनो जदुश्रेष्ठ श्रीनिवासः सदामुनः भूतावासो वासुदेव सर्वासुरीणयो नलः दर्पः दर्पदो द्रप्ता दुर्धरो अथा पराजितः विश्वमूर्ति महामूर्ति दीप्तिमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः सदाननः
एको नैकः सवहकः कं किं जत्पदम् अनुत्तमं लोकबन्धु लोकनाथो माधव भक्तवत्सलः सुवर्णवर्णो हेमांग वरांग सन्दनांगदे विरहाभिसमशून्यो द्रोदाश्चिरश्चलश्चलः अमानिमानदमान्यो लोकस्वामी त्रिलोकदृक् सुमेधा मेधजो धन्य सत्यमेधाधराधरः तेजोभृषद्युतिधरः सर्वशस्त्रभुजाम्बरः प्रग्रहो निग्रह व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्ति चतुर्बाहु चतुर्व्यूह चतुर्गदेः चतुरात्मा चतुर्भाव चतुर्वेद विदकपात् समावर्तो अनिर्वृतात्मा दुर्जयो दुरतिक्रमः दुर्लभ दुर्गम दुर्गो दुरावासो दुरारिः शुभांगो लोकसारंगः सुदन्तु स्तन्तुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भव सुंदर सुन्दो रत्ननाभ सुलोचनः अर्कवाजसन शृंगे जयन्तः सर्वबीजये सुवर्णबिन्दुरक्षभ्य सर्वभागीश्वरेश्वरः महाह्रदो महागर्तो महाभूतो महानिधे कुमुदः कुन्दरः कुन्द पर्जन्य पावनन्निलः अमृताशमृत वपुः सर्वज्ञ सर्वतोमुखः सुलभ सुब्रत सिद्ध शत्रुजित् शत्रुतापनः न्यग्रदो दुम्बरो स्वस्थ चाणुतान्द्रान्द्रनिषूदनः सहस्रार्चि सप्तजिह्व सप्तेधा सप्तवाहन अमूर्तिरनुगो अर्चिन्त्यो भयकृत् भयनाशनः अणुबृहत्कृश स्थूलो गुणभूत निर्गुण महान् अद्रुतः स्वद्रुतः स्वस्य प्राग्वंश वंशवर्धनः भारभृत्कथितो जोगी जोगी सह सर्वकामदः आश्रम श्रवणख्याम सुपन्न वायुवाहनः धनुर्धरो धनुर्वेदो दण्ड दमयितादमः अपराजित सर्वसहो नियन्ता नियमो नियमः सत्त्ववान् सात्विक सत्य सत्य धर्मपरायणः अभिप्रायः प्रयारोह प्रियकृत् प्रतिवर्धनः विहाय सगति ज्योति सुरुचि हुद्भुग्विभुः रवि विरोचन सूर्य सविता रविलोचनः अनंत हृदयभुक्ता सुखदो नैकजग्रजः अनिर्विण्णो सदामर्षि लोकाधिष्ठानमद्भुतः सनातनात्मः कपिलः कपिरव्ययः स्वस्ति स्वस्ति कुस्वस्ति स्वस्ति कुत् स्वस्ति भुक् स्वस्ति दक्षिणः औरद्रः कुण्डली चक्रे विक्रमोर्जित शासनः शब्दातिग शब्दसः शिशिरः सर्वरीकरः अक्रूरः पेषणो दक्षो दक्षिणः क्षमणाम्बरः विद्वतमो विदभ्यय पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यदुःस्वप्ननाशनः विरहारक्षण सन्तो जीवनः पर्यवस्थितः अनन्तरूप अनन्त सिद्धित मन्युभयापः चतुरस्रोगभिरात्मा वेदिश व्याधिशोद्दिशः अनादि भूर्भुव लक्ष्मी सुपिरो रुचिरांगदः जननो जनजन्मादि भीम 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 पराक्रमः अधारिणयो धाता पुष्पहास प्रजागरः ऊर्ध्वगः सत्पथाचार प्राणदः प्रणवापणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञ यज्ञपति जज्वा यज्ञाज्ञ यज्ञवाहनः यज्ञभृज्यज्ञकुज्यज्ञ यज्ञभुक् यज्ञसाधन यज्ञातकृत यज्ञ गुह्य मन्मनाद एव च आत्मजोनि स्वयं जातो वैखनः सामगायनः देवकीनन्दन स्रष्टा क्षितिसः पापनाशनः शङ्खभृद्नन्दकी चक्रे सङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षभ्य सर्वप्रहारणायुध ओम नमः एते वनमाळी गदी सांगी शंखी चक्री च नंदकी श्रीमान्नारायण विष्णु वासुदेवो विरक्ष्यतो श्री वासुदेव विरक्ष्यतो ओम नमः एते